ओम श्री गुरुभ्यो नमः हरि ओम नेत्राजन्यः केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मत्सोदय नमः त्रिविक्रमाय नमः वामनाय नमः त्रिधराय नमः ऋषिकेशाय नमः भद्रनाभाय नमः दामोदराय नमः जगदीशाय नमः वासुदेवाय नमः प्रजन्नाय नमः कृताय नमः पुरुषोत्तमाय नमः दोक्षिताय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः त्रिकृष्णाय नमः त्रिकृष्णपरब्रह्मणे नमः श्रीशतवरदुर्गाय ये देवं बालकाः ये तेषां विरोधेन ब्रह्मकर्म समारभेषु ओम भूः ओम स्वः ओम महामञ्जनः ओम तमः ओम सत्यं मनसुरेण्यं भर्गो श्रीमहि धियो यो नः प्रचोदयात् मा भोज्यति रमन्तं ब्रह्मापूर्वस्त्रं श्री भगवदाग्नेय भवत्रि चतुर्दशवे शबनेन्द्रिय महत्ये श्री महाविष्णुराग्नेय ब्रह्मणस्य अद्य ब्रह्मणः अद्य वरादे शिवराः कृते वयसुन्दरे कलियुगे ब्रह्मवादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरुवालक्षद्वीपागे श्रीशैलस्य वायुद्वीपागे महानद्यो मध्यदेशे अस्मिन् वर्तमान व्यावहारिक शान्तमान श्री गौरवमंवत्सरे शुभपक्षे रोहितो शुभपासने शुभनक्षत्र शुभयोग शुभकरण एवं क्रमविशेष प्रतिष्ठायाम् अस्य शुभलितस्य यजमानस्य गोत्रस्य नन्दस्य गौतमगोत्रस्य गोपाल आचार्यस्य सत्यवती नाम्नस्य यामिनी नाम्नस्य धामिनी नाम्नस्य हरब्रह्मानं गौतमगोत्रस्य निरामाचरणस्य मणिरामाचरणस्य लक्ष्मी नरसिंहनाम्नस्य हरब्रह्मानं गौतमगोत्रस्य नागेन्द्र कृष्णमाचरणस्य सूर्यमणिनन्दस्य ऐश्वर्यानन्दस्य हेमन्तनन्दस्य सहकुटुम्बानां ब्रह्मज्योतस्य आदित्यनन्दस्य कल्याणनन्दस्य अच्युतानन्दस्य रतिकानन्दस्य सहकुटुम्बानां तनामगोत्रस्य अशोकचरणनन्दस्य लक्ष्मीबाईनन्दस्य सन्तोषकुमारनन्दस्य अवज्योतिनन्दस्य कार्तिकेयनन्दस्य भारतीयनन्दस्य स्वातिनन्दस्य सहकुटुम्बानां अशोकनन्दस्य लक्ष्मी सहकुटुम्बानां वात्सल्यगोत्रस्य रामानन्दस्य लक्ष्मीनन्दस्य अमृतानन्दस्य अनुराधानन्दस्य सहकुटुम्बानां उपेन्द्रगोत्रस्य अशोकनन्दस्य गोपालनन्दस्य कौशिकनन्दस्य चोरयादवनन्दस्य सहकुटुम्बानां सुवर्णगोत्रस्य चन्द्रमूर्तिनन्दस्य वैशालीनन्दस्य सहकुटुम्बानां बालगोत्रस्य वेङ्कटरमणानन्दस्य श्रीदेवीनन्दस्य साई मनोश्रीनन्दस्य साई मनोश्रीनन्दस्य सहकुटुम्बानां जगदालगोत्रस्य नारायणनन्दस्य अन्नपूर्णानन्दस्य शशाङ्कनन्दस्य कृष्णदायनन्दस्य सहकुटुम्बानां बालगोत्रस्य नारायण कृष्णरेड्डिनन्दस्य ओमानन्दस्य साईवेदं रेड्डिनन्दस्य सहकुटुम्बानां त्रिगुणगोत्रस्य शरचन्द्ररेड्डिनन्दस्य तृतीयानन्दस्य भगवान् रेड्डिनन्दस्य शोभानन्दस्य सहकुटुम्बानां सुप्रियानन्दस्य सहकुटुम्बानां कुर्जनगोत्रस्य अश्वथरेड्डिनन्दस्य मनीषानन्दस्य सहकुटुम्बानां सांख्यायनगोत्रस्य श्रीचरणनन्दस्य विजयलक्ष्मीनन्दस्य श्रीकान्तनन्दस्य अनुजनन्दस्य वर्धिकानन्दस्य श्रीनाथनन्दस्य द्रवन्दिनन्दस्य सहस्रानन्दस्य सहकुटुम्बानां चरगुणगोत्रस्य महिपालरेड्डिनन्दस्य मञ्जुलानन्दस्य यशवन्तरेड्डिनन्दस्य कवितानन्दस्य सहकुटुम्बानां सौरसेनगोत्रस्य मनोचरणनन्दस्य सुजातानन्दस्य कृष्णानन्दस्य बालाजी वेङ्कटनन्दस्य सहकुटुम्बानां धानगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां अवंशगोत्रस्य वंशीकृष्णानन्दस्य हेमदानन्दस्य सहकुटुम्बानां वैद्युतिमहाराजगोत्रस्य विजयकुमारानन्दस्य कल्याणानन्दस्य विष्णुवर्णिकानन्दस्य ध्रुवन् सूर्यानन्दस्य सहकुटुम्बानां विपुलचन्द्रगोत्रस्य विकासानन्दस्य पापणीनन्दस्य लक्ष्मीश्रीनन्दस्य वैभवानन्दस्य सहकुटुम्बानां विपालगोत्रस्य नागवेन्द्रसङ्गीतानन्दस्य मौलिकानन्दस्य नाञ्जलिरामानन्दस्य वेङ्कटरमणस्य श्यामलानन्दस्य सहकुटुम्बानां वैपालगोत्रस्य बाबूरामानन्दस्य शिवकुमारानन्दस्य कृष्णकिरणानन्दस्य विनय कार्तिकनन्दस्य दीप्ति माधुरीनन्दस्य कियानन्दस्य रोहितानन्दस्य सहकुटुम्बानां बसवनेरगोत्रस्य सत्यनारायणानन्दस्य चन्द्रकलानन्दस्य नवीनकुमारानन्दस्य सुनीतानन्दस्य सहस्रानन्दस्य लक्ष्मीनानन्दस्य सहकुटुम्बानां यादवगोत्रस्य मोहन रेड्डिनन्दस्य वाणीनन्दस्य ऋषिकेश रेड्डिनन्दस्य सहकुटुम्बानां चरगुणगोत्रस्य वेणुगोपाल रेड्डिनन्दस्य उमारेड्डिनन्दस्य हर्षवर्धन रेड्डिनन्दस्य हरिवर्धन रेड्डिनन्दस्य सहकुटुम्बानां भारद्वाजगोत्रस्य फणिरानन्दस्य शेषानन्दस्य वेङ्कटश्रीकान्तनन्दस्य
आदित्य गौरवस्य कृतिकानन्दस्य अनिल कुमार गौरवस्य अवंतिकानन्दस्य सहकुटुम्बानां कौंडिन्य गोत्रस्य श्रीधर गौरवस्य राधिकानन्दस्य सौम्यानन्दस्य विजय जयगौरवस्य श्राव्यानन्दस्य सहकुटुम्बानां कौंडिन्य गोत्रस्य नागभूषण गौरवस्य स्वरूपानन्दस्य साहित्य गौरवस्य संगीतानन्दस्य सहकुटुम्बानां जगदाभरण गोत्रस्य वेंकटरमणमूर्तिनन्दस्य अरुणानन्दस्य फल्गुनीनन्दस्य सहकुटुम्बानां रामानुजगोत्रस्य संदीपनन्दस्य रावणीनन्दस्य श्रीकान्तनन्दस्य सहकुटुम्बानां भारत ब्रह्मणिगोत्रस्य नागराजनन्दस्य श्रीलतानन्दस्य शिवकुमारानन्दस्य आकांक्षानन्दस्य सहकुटुम्बानां श्रीभरद्वाजगोत्रस्य अप्पाजी सद्गुरुदेवानन्दस्य ईश्वरानन्दस्य सत्यवतीनन्दस्य लोकेशानन्दस्य नन्दितानन्दस्य गुरुधरानन्दस्य मीरानन्दस्य किशोरानन्दस्य श्रीलतानन्दस्य सहकुटुम्बानां रतनगुरुगोत्रस्य निखिलानन्दस्य निकितानन्दस्य निजश्रीनन्दस्य सहकुटुम्बानां आदिवासीगोत्रस्य स्वर्णानन्दस्य कर्णश्रीनन्दस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य कनकराजनन्दस्य सीतानन्दस्य रत्रिकनन्दस्य साईरक्षितानन्दस्य सहकुटुम्बानां दक्षिणमहामण्डलगोत्रस्य शंकरानन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरानन्दस्य भानुतेजनन्दस्य मीरानन्दस्य गौतमनन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतानन्दस्य सुवर्णानन्दस्य संहितानन्दस्य चैतानन्दस्य सहकुटुम्बानां भारतगोत्रस्य साम्बशिवदीपनन्दस्य शैलजानन्दस्य श्राव्यानन्दस्य श्रुतिनन्दस्य प्रभादेवीनन्दस्य सहकुटुम्बानां वसिष्ठमहागोत्रस्य ऐदेशानन्दस्य श्रावणीनन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहननन्दस्य रेणुकानन्दस्य साईकृष्णानन्दस्य प्रीतिनन्दस्य सहकुटुम्बानां चन्द्रगुरुगोत्र सन्तोषकुमारनन्दस्य रजितानन्दस्य रेणुकानन्दस्य साईकृष्णानन्दस्य प्रीतिनन्दस्य सहकुटुम्बानां चन्द्रगुरुगोत्रस्य सन्तोषकुमारनन्दस्य रजितानन्दस्य वेंकटरमणानन्दस्य सहकुटुम्बानां गुरुगोत्रस्य रवीन्द्रनाथरेड्डिनन्दस्य सुभाषरेड्डिनन्दस्य निहाररेड्डिनन्दस्य कार्तिकरेड्डिनन्दस्य रामसुब्बारेड्डिनन्दस्य नागलक्ष्मीनन्दस्य सहकुटुम्बानां कष्टपरिशोधस्य अनुजनन्दस्य अभिषानन्दस्य सहकुटुम्बानां कष्टपरिशोधस्य प्रवीणकुमारनन्दस्य उमानन्दस्य ऋत्विकानन्दस्य मानसीनन्दस्य सहकुटुम्बानां भारद्वाजगोत्रस्य दत्तुषानन्दस्य उमानन्दस्य विनायकानन्दस्य सहकुटुम्बानां पाण्डवगोत्रस्य बालकृष्णानन्दस्य मंजुरानन्दस्य नीरदानन्दस्य तेजस्वीनन्दस्य मेधस्वीनन्दस्य देवांशानन्दस्य सहकुटुम्बानां सुगर्लगोत्रस्य दयानन्द यादवानन्दस्य वरलक्ष्मीनन्दस्य वाणीशनन्दानन्दस्य नागराजयानन्दस्य सहकुटुम्बानां कुलमानगोत्रस्य रोशनन्दस्य इंदोनन्दस्य अक्षितानन्दस्य निष्ठानन्दस्य सहकुटुम्बानां कण्डगुरुगोत्रस्य साईनन्दस्य प्रतिभानन्दस्य षण्मुखानन्दानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य जयराम गौरवस्य रानीनन्दस्य अरुणकुमारनन्दस्य निकितानन्दस्य हर्षवर्धनन्दस्य सहकुटुम्बानां चंद्रबालगोत्रस्य हरिप्रसादरेड्डिनन्दस्य ज्योतिनन्दस्य जितेन्द्र प्रसादरेड्डिनन्दस्य विनीत प्रसादरेड्डिनन्दस्य सहकुटुम्बानां रतनामगोत्रस्य जयकुमारनन्दस्य लतादेवीनन्दस्य आर्द्रानन्दस्य आर्यनन्दस्य सहकुटुम्बानां आरट्यगोत्रस्य हनुमन्तनन्दस्य लक्ष्मीनन्दस्य भारतानन्दस्य पार्थिवनन्दस्य रुक्मिणीनन्दस्य आदित्यानन्दस्य सहकुटुम्बानां मुद्रपालगोत्रस्य सुधाकररेड्डिनन्दस्य सर्वजनानन्दस्य वंशीकृष्णानन्दस्य हरिदिव्यानन्दस्य स्वर्णवेदीनन्दस्य मयूखानन्दस्य सहकुटुम्बानां टंगुटूरुगोत्रस्य वरुणकुमाररेड्डिनन्दस्य सुष्मानन्दस्य तन्विहानन्दस्य मदनमोहनरेड्डिनन्दस्य भूलक्ष्मीदेवीनन्दस्य वरुणकुमाररेड्डिनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य धनचक्रगौरवस्य राजेश्वरानन्दस्य हर्षवर्धनगौरवस्य सहकुटुम्बानां सनातनगोत्रस्य सिद्धार्थानन्दस्य जयलक्ष्मीनन्दस्य शोभाराणीनन्दस्य सहकुटुम्बानां गौतमगोत्रस्य रामगोपालरेड्डिनन्दस्य श्रावणीनन्दस्य गोवर्धनरेड्डिनन्दस्य विजयलक्ष्मीनन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य वेणुगोपालनन्दस्य सहकुटुम्बानां वाणीश्रीनन्दस्य विनीतनन्दस्य प्रत्युषानन्दस्य सहकुटुम्बानां कुमारगोत्रस्य अक्षतरेड्डिनन्दस्य पद्मानन्दस्य राजेशरेड्डिनन्दस्य नम्रतानन्दस्य सहकुटुम्बानां पेदवालगोत्रस्य
रविशंकरनंदस्य रजनीनंदस्य उमा महेश्वरनंदस्य विजयलक्ष्मीनंदस्य धर्मगुरुमानं विशिष्टगोत्रस्य विश्वनाथ रवीन्द्रनंद निर्मलानंद अभिजितनंदस्य सहकुटुम्बानां भरद्वाजगोत्रस्य मंगलनारायणनंदस्य निखिलानंदस्य धर्मगुरुमानं कैसवगोत्रस्य रामादेवीनंदस्य मनोधरनंदस्य शोभिरानंदस्य धर्मगुरुमानं कौलिकगोत्रस्य श्री हरिहर भास्कर पुल्लंगाड़ी शर्मानंदस्य मीनाक्षी देवनंदस्य देशनंदस्य सहकुटुम्बानां नंगुलगोत्रस्य संतोष रेड्डिनंदस्य अशस्वीनंदस्य अंजनी रेड्डिनंदस्य प्रजय रेड्डिनंदस्य धर्मगुरुमानं कौलिकगोत्रस्य वसंत गौनंदस्य वसंत गौनंदस्य श्री ज्योतिनंदस्य दीपांश गौनंदस्य लक्षितनंदस्य सावित्रीनंदस्य सहकुटुम्बानां मंगलगोत्रस्य वीर प्रवीण रेड्डिनंदस्य चैतन्यनंदस्य आरुषंदस्य निर्मानंदस्य सहकुटुम्बानां शिवगोत्रस्य वेंकट कुमारनंदस्य स्टेलानंदस्य सूर्यकुमारनंदस्य कार्तिकेयनंदस्य सहकुटुम्बानां पैकिगोत्रस्य अरुणकुमारनंदस्य बबितानंदस्य गणेशनंदस्य गोवर्धननंदस्य पैकिगोत्रस्य अरुणकुमारनंदस्य सत्यसुतानंदस्य सुदीक्षानंदस्य शिवांशेनंदस्य चंद्रकलानंदस्य सहकुटुम्बानां कोणार्गोत्रस्य दुर्गाप्रसादनंदस्य सुब्रह्मण्यनंदस्य यशवंतनंदस्य श्यामानंदस्य सहकुटुम्बानां कौलिकगोत्रस्य वासुगोनंदस्य काव्यानंदस्य प्रणवीनंदस्य यशस्वीनंदस्य सहकुटुम्बानां धनगोत्रस्य राधाकृष्णमूर्तिनंदस्य श्रीधरनंदस्य दिनेश कुमारनंदस्य श्रावणनंदस्य ईरानंदस्य सहकुटुम्बानां मुकुंदगोत्रस्य रंजित कुमारनंदस्य प्रियांकानंदस्य अभियानंदस्य आर्यनंदस्य सहकुटुम्बानां शैलगोत्रस्य मोहन रेड्डिनंदस्य सुचित्रानंदस्य श्री कवलनंदस्य श्री लक्ष्मणनंदस्य राजारेड्डिनंदस्य सहकुटुम्बानां मध्यमेगोत्रस्य तरवीनंदस्य भाग्यनंदस्य श्रीनिवासनंदस्य कवितन सिद्धार्थन सहस्रनंदस्य सहकुटुम्बानां सोमनाथगोत्रस्य इंदिरानंदस्य मोहन शिवकुमारनंदस्य श्रीनंदस्य अभिषेकनंदस्य सहकुटुम्बानां कमलगोत्रस्य रंगायगौनंदस्य मंगमानंदस्य जयरामगौनंदस्य तुलसीनंदस्य सहकुटुम्बानां बुद्धनगर ब्रह्मशिवगोत्रस्य शिवकुमारनंदस्य भवानीनंदस्य विवेककुमारनंदस्य श्रुतिनंदस्य सहकुटुम्बानां श्रीमंतगोत्रस्य वेंकटकृष्णमूर्तिनंदस्य वीरवाणीनंदस्य दाक्षायणंदस्य निबंधनंदस्य सहकुटुम्बानां पशुपतिगोत्रस्य अशोककुमारनंदस्य शारदानंदस्य दुर्योधनंदस्य दियानंदस्य हरीशनंदस्य पप्पूनंदस्य सहकुटुम्बानां श्रीवत्सगोत्रस्य जगन्मोहननंदस्य भावनानंदस्य साई मानसनंदस्य भारतीनंदस्य सहकुटुम्बानां राजनागोत्रस्य श्री कल्याणानंदस्य दुर्गाराणीनंदस्य श्री वैष्णवनंदस्य सहकुटुम्बानां कैसवगोत्रस्य मुकेश जयसिंहनंदस्य सोनीनंदस्य विकासनंदस्य अभिषेकनंदस्य सहकुटुम्बानां पीतरगोत्रस्य राकेशनंदस्य सहकुटुम्बानां पुनमनोवर्धस्य कोटीश्वरनंदस्य देशकुमारनंदस्य वेंकटसायनंदस्य हर्षितानंदस्य सहकुटुम्बानां नागेन्द्रमोहनशिवगोत्रस्य अजित कुमारनंदस्य मनीषानंदस्य एकानंदस्य कीर्तनंदस्य ध्रुवनंदस्य गौतमनंदस्य सहकुटुम्बानां पशुपतिगोत्रस्य सुब्बा रावनंदस्य वेंकटरामानंदस्य शिवप्रसादनंदस्य सावित्रीनंदस्य गौतमतेजनंदस्य सुधारानंदस्य विवाहनंदस्य सहकुटुम्बानां गौतमगोत्रस्य फणिकुमारनंदस्य सौजन्यनंदस्य वेंकटनागेन्द्रनंदस्य सहकुटुम्बानां सूर्यगोत्रस्य बच्चू राजेंद्रनंदस्य सुरेखानंदस्य शिवरामकृष्णप्रसादनंदस्य बालाजी प्रसादनंदस्य कलावतीनंदस्य सहकुटुम्बानां धनंजयगोत्रस्य वीरवेंकट सत्यनारायण वर्मनंदस्य वारिनंदस्य विधर्मनंदस्य लक्ष्मीशुद्धनंदस्य सहकुटुम्बानां वशिष्ठगोत्रस्य वेंकट सोमरनंदस्य शिल्पानंदस्य दियानंदस्य अर्जुनंदस्य सहकुटुम्बानां मुरागोत्रस्य महेशनंदस्य शारदानंदस्य सुमनंदस्य मीनाक्षीनंदस्य सहकुटुम्बानां पुलिगोत्रस्य राजेंद्रनंदस्य राजेंद्र निर्वाणस्य निदेशनं प्रणीशनं सहकुटुम्बानां चंद्रगोत्रस्य वेंकट गुरुचरणनंदस्य कार्तिकनंदस्य मधुरमानंदस्य महालक्ष्मी साहित्योद्यानंदस्य श्रीनिवासानंदस्य सत्यवादिनंदस्य सहकुटुम्बानां जवलगिगोत्रस्य शंकरानंदस्य शोभानंदस्य शिवकुमारनंदस्य राधिकानंदस्य गायत्रीनंदस्य महेशनंदस्य दिव्यानंदस्य सहकुटुम्बानां भरतगोत्रस्य रतन भागवतन संध्यानंदस्य ऐश्वर्यनंदस्य कशिधरन कार्तिकराजन सहकुटुम्बानां मत्सरगोत्रस्य अभिषेकनंदस्य रेणुकानंदस्य अर्जुननंदस्य सहकुटुम्बानां श्री भगवताय नमः सायंकाले देवी पुत्रदेवता पूजांच करिष्ये श्री भगवताय नमः देवी पुत्रदेवता पूजांच करिष्ये ओम ज्ञानं सर्वमंगल मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके देवी नारायणी नमस्ते श्रीमात्रे नमः ओम श्रीमात्रे नमः ध्यानं सर्वमंगल मांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके देवी नारायणी नमस्ते श्रीमात्रे नमः
ध्यायामि ध्यानं समर्पयामि आवाहयामि सिंहासनार्थं महिमां समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्ध आसने समर्पयामि शुद्धोदकस्नानं शुद्ध आसने समर्पयामि ओम श्रीमात्रे नमः वस्त्रैर्मार्गं पुष्पान् समर्पयामि ओम श्रीमात्रे नमः यज्ञोपवीतार्थम् अक्षतान् समर्पयामि ओम श्रीमात्रे नमः अलङ्करणार्थं पुष्पान् समर्पयामि ओम श्रीमात्रे नमः नानाविधाः परिमलपत्रपुष्पं पूजामि कुमारार्चनं करिष्ये ओम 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 प्रकृते नमः विद्याय नमः विद्याय नमः प्रकृते नमः विद्याय नमः श्रद्धाय नमः भगवते नमः श्रव्ये नमः परमात्मिकाय नमः वाचाय नमः रत्नालयाय नमः वरदाय मनसे नमः स्वाहाय नमः पदाय नमः सुधाय नमः दत्ताय नमः हिरण्मयाय नमः लक्ष्म्याय नमः नित्यपुष्टाय गवावर्त्याय नमः आदित्याय नमः नित्याय नमः दीप्त्याय नमः वसुधाय नमः वत्सलाय नमः कामाक्षाय नमः कामाक्षाय नमः संभवाय नमः प्रदाय नमः बुद्धे नमः